काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गी परमां कलाम् उपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचरणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केशां चित्पवतु चिद्विलासानाम् आम्रतरुमूलवसते राधिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सव माम्नाय रहस्यमन्तरमवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीं निदृश्येन अनुबद्धां मम मानसमरुणिम सर्वस्वसम्प्रदायेन अंकितशङ्करदेहम् अंकुरितरोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षां काञ्चीदद्भुतां बालां मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसालकुचभारमन्दगमनेन मध्ये काञ्ची मनो मे मनसि जसाम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीम् अम्बुमयीमिन्दुमयीम् अम्बामनुकम्पामादिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्दारहसिते स्याता मध्ये च वाङ्मनोतीता सीतालोचनपाते स्मितकुचसीम्नि शाश्वती माता।